शुभदरो श्रीमान् गोत्रः नामधेयस्य इक्ष्वाकुलगोत्रोद्भवस्य रविकुमार नामधेयस्य सुजातनामधेयवत्यः धात्रलिखितनामधेयवत्य धात्रिरन्वितानामधेयवत्यः क्षेमश्चर्यधैर्यविजयावहयोरोग्यैश्वर्याभि मनोभीष्टाफलसिद्ध्यर्थम् अनपकुलगोत्रोद्भवस्य वेङ्कटकृष्णारावगुप्तनामधेयस्य वासवीनामधेयवत्यः निहारसायिनामधेयस्य लक्ष्मीमोक्षितानामधेयवत्य वेङ्कटप्पारावनामधेयस्य कृष्णकुमारनामधेयवत्य क्षेमस्थैर्य धैर्यविजयावहयोरोग्यैश्वर्याभि मनोभीष्टाफलसिद्ध्यर्थम् अष्टरोजमानस्य दूलिबालगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य कोटीश्वरम्मनामधेयवत्य नागेश्वररावनामधेयस्य उमानामधेयवत्य वसन्तलक्ष्मीनामधेयवत्य वैडबालगोत्रस्य अनन्तवरलक्ष्मीनामधेयवत्य मणिकण्ठनामधेयस्य दुर्गाप्रसादनामधेयस्य जयश्रीनामधेयवत्य कविश्रीनामधेयवत्य श्रीशैवीनामधेयवत्य वैडबालगोत्रस्य वेङ्कटेश्वररावनामधेयस्य अरुणकुमारनामधेयवत्य मनोजकुमारनामधेयस्य गोपालरावनामधेयस्य क्षेवल्लगोत्रस्य राजेन्द्रनामधेयस्य सुमलतानामधेयवत्य भव्यश्रीनामधेयवत्य वैडबालगोत्रस्य किशोरनामधेयस्य अनुराधनामधेयवत्य अरुणावाग्देवनामधेयवत्य उल्लोटगोत्रस्य श्रीनिवासरावनामधेयस्य रमाकोटेश्वरनामधेयवत्य सायिमणिकण्ठनामधेयस्य सुप्रियानामधेयवत्य सायिभवितानामधेयवत्य दिनबालगोत्रस्य किशोरनामधेयस्य श्रीलक्ष्मीनामधेयवत्य ऋतिक्नामधेयस्य रसज्ञनामधेयवत्य जानकुलगोत्रस्य नरसिंहरावनामधेयस्य प्रत्यूषानामधेयवत्य साल्मलीरामन्नामधेयस्य कमण्डलराजगोत्रस्य वेङ्कटेश्वरनामधेयस्य तिरुपतम्मनामधेयवत्य नागेश्वररावनामधेयस्य कमलानामधेयवत्य गमलेश्वरनागानामधेयवत्य उल्लोटगोत्रस्य वेङ्कटरावनामधेयस्य सौजन्यनामधेयवत्य वासवीनामधेयवत्य तरुण्नामधेयस्य तिरुगुणगोत्रस्य साम्बसवरावनामधेयस्य रजनीनामधेयवत्य रामनामधेयस्य हरीशनामधेयस्य ऐनोडगोत्रस्य वेङ्कटेश्वररावनामधेयस्य सुनीलकुमारनामधेयस्य मौनिकानामधेयवत्य लास्यानामधेयवत्य कौशिकरावनामधेयस्य तरुणकुमारनामधेयस्य चन्द्रिकानामधेयवत्य श्रीवल्लयनामधेयवत्य शक्तिनन्दननामधेयस्य पशुनोलगोत्रस्य नवीन्नामधेयस्य गोपावतीनामधेयवत्य मौनिकाचन्द्रनामधेयस्य तारकरामयनामधेयस्य अष्टरोजमानस्य सुदर्शनगोत्रोद्भवस्य हेमन्तनामधेयस्य महेश्वरनामधेयवत्य विघ्नेशनामधेयस्य वैष्णवीनामधेयवत्य चट्नेलगोत्रस्य रविकुमारनामधेयस्य सुजातनामधेयवत्य साईभास्करनामधेयस्य देवेन्द्रगोत्रोद्भवस्य नागराजनामधेयस्य हिमबिन्दुनामधेयवत्य भीमनाथनामधेयस्य वेङ्कटओङ्कारनामधेयस्य साम्राज्यनामधेयवत्य कन्नडगोत्रस्य गणपतिनामधेयस्य वेङ्कटवामनामधेयवत्य जनकनीलगोत्रस्य सीतानामधेयवत्य हर्षानायुडुनामधेयस्य कल्याणीनामधेयवत्य रियांशुडोलीनामधेयस्य वैडबलगोत्रस्य पद्मावतीनामधेयवत्य श्रीधरनामधेयस्य अञ्जलनामधेयवत्य वैडबलगोत्रस्य रामोजीरावनामधेयस्य लक्ष्मीनामधेयवत्य रेवन्तसायिनामधेयस्य उत्कृष्टनामधेयवत्य सानकब्रह्मजगोत्रस्य गोविन्दनामधेयवत्य विजयमोहननामधेयस्य श्रुतीनामधेयवत्य निहांशनामधेयस्य मिथिलगुरुगोत्रस्य हेमन्तकुमारनामधेयस्य विजयलक्ष्मीनामधेयवत्य यशस्वीनामधेयवत्य नकुलगोत्रस्य अशोकरेड्डिनामधेयस्य सङ्गमीनामधेयवत्य पर्णिकानामधेयवत्य कमण्डलराजगोत्रस्य सूर्यनामधेयस्य सीतम्मनामधेयवत्य रामकृष्णनामधेयस्य सुनीलनामधेयवत्य सञ्जयनामधेयवत्य वर्षिणीनामधेयवत्य चन्नैलगोत्रस्य चन्नकेश्वरनामधेयस्य ज्योतिनामधेयवत्य वल्लभगोत्रस्य वेङ्कटेश्वररावनामधेयस्य मन्दम्मनामधेयवत्य रेणुकादेवनामधेयवत्य सात्विकानामधेयवत्य सुशीलम्मनामधेयवत्य चन्नैलगोत्रस्य हनुमन्तरावनामधेयस्य राजेश्वरीनामधेयवत्य चात्विकनामधेयस्य तक्षकानामधेयवत्य नगरेकगोत्रस्य सङ्गम्मनामधेयवत्य शिवारेड्डिनामधेयस्य पद्मानामधेयवत्य जनैलगोत्रस्य गोपालकृष्णनामधेयस्य स्वप्नानामधेयवत्य त्रिनाथनामधेयस्य जानमनामधेयवत्य हरिनामधेयस्य शिवगोत्रस्य रामनामधेयस्य अन्नपूर्णनामधेयवत्य विनोदनामधेयस्य लावण्यनामधेयवत्य इन्दूनामधेयवत्य तारकनामधेयस्य पवारगोत्रस्य रामकृष्णनामधेयस्य स्वाधीनामधेयवत्य चेतनसायिनामनामधेयस्य शिवकृष्णनामधेयस्य रामलानामधेयवत्य आध्यानामधेयवत्य स्वामिनामधेयवत्य भिक्षारनामधेयवत्य उल्लोटगोत्रस्य श्रीनिवासरावनामधेयस्य इन्द्रयाज्योतिनामधेयवत्य ईश्वरभवानी वेङ्कटकृष्णप्रसादनामधेयस्य श्रीहर्षितानामधेयवत्य पत्नगोत्रस्य श्रीनिवासरावनामधेयस्य
पत्रनगोत्रोद्भवस्य धन्यवादरावनामधेयस्य शेषगिरिरावनामधेयस्य शेषकुमारनामधेयस्य उदयकरणामधेयस्य देवनेनगोत्रस्य कृष्णानामधेयस्य प्रभावतीनामधेयस्य नरेन्द्रनामधेयस्य ममतानामधेयस्य मोक्षत्रनामधेयस्य भववेणुनामधेयस्य स्नेहरतनामधेयस्य रियांशनामधेयस्य चन्द्रलोकोत्रस्य वेङ्कटनारायणनामधेयस्य कुमारनामधेयस्य पवनकृष्णनामधेयस्य श्रीवाणीनामधेयस्य त्रिलक्ष्मीनामधेयस्य कमलनामधेयस्य गोपीनामधेयस्य सुजातनामधेयस्य कृष्णानामधेयस्य माणिक्यनामधेयस्य तनुश्रीनामधेयस्य छत्रगोत्रस्य वेङ्कटश्रीनिवासरावनामधेयस्य लक्ष्मीवसुन्धरादेवनामधेयस्य कौण्डिन्यगोत्रस्य शिवरामकृष्णनामधेयस्य दिव्यानामधेयस्य यशवन्तनामधेयस्य वैडबालगोत्रस्य नरसिंहरावनामधेयस्य कृष्णकुमारनामधेयस्य शिवशङ्करनामधेयस्य सृजनानामधेयस्य अक्षत्रगोत्रस्य आञ्जनेयनामधेयस्य सुधाकरनामधेयस्य सायहन्वितानामधेयस्य निशाशरण्यनामधेयस्य कमलनामगोत्रस्य मधुसूदननामधेयस्य धनम्नामधेयस्य अनुजानामधेयस्य श्रावणीनामधेयस्य शिवनामगोत्रस्य अनिलनामधेयस्य श्रावणीनामधेयस्य विहारानामधेयस्य पशुनीलगोत्रस्य नागेश्वररावनामधेयस्य विजयलक्ष्मीनामधेयस्य कार्तिकगोपेन्द्रनामधेयस्य भव्यश्रीनामधेयस्य क्षेमस्थैर्य धैर्य विजयावहायोग्यस्वर्याभि मनाभीष्टावरसिद्ध्यर्थः संकल्पित श्री भ्रमराम्बादमेतरामलिङ्गेश्वरस्वामिदेवता दिव्यकल्याणमहोत्सवाङ्गत्वेन आदौ निर्विघ्नेन परसमाप्त्यर्थं श्रीमहागणाधिपते पूजाञ्च करिष्ये महेरणाध्यक्षरे योऽवस्तवतमूर्धः तस्य भाग्येदेन कुशतेरवमादरः तस्मारङ्गमाभो यस्य क्षयाय जन्मदाभोजनेदाजनः शुद्धोदकस्नानं निर्पयामि शुद्धोदकस्नानानन्तरं फलक्षतिस्वम् अभिवस्त्रादोदनानि परजावधेनोद्रगा पूजमानः अभिचन्द्रावृत्तवेन हिरण्याभ्यस्वान्दतनो देवसोम पूजयामि गम्भो शुभगाय नमः गम्भो कपिलाय नमः गम्भो गजकन्यकाय नमः गम्भो लम्बोदराय नमः गम्भो विकटाय नमः गम्भो विघ्नराजाय नमः गम्भो धूमकेतवे नमः गम्भो गणाध्यक्षाय नमः गम्भो गजाननाय नमः गम्भो वक्रतुण्डाय नमः गम्भो शूर्पकर्णाय नमः गम्भो हेरम्बाय नमः गम्भो स्कन्दपूर्वजाय नमः गम्भो सर्वसिद्धिप्रदायकाय नमो नमः इत्यादिकं नानाविध परिमल पत्रपुष्पपूजां समर्पयामि साक्षात् धूमाग्रावयामि दीपं दर्शयामि कल्याणमण्डपे सिंहासने दिव्यकल्याणमहोत्सवाङ्गत्वेन लीलानुभव श्रीत्यर्थं श्रीप्रभ्राम्बादमेतरामलिङ्गेश्वरस्वामिदेवता मूर्त्यो परमेश्वरो सिंहासनारोप्य अक्षतारोपणं विज्ञाप्य श्री रामलिङ्गेश्वरस्वामि पादप्रक्षाल्याचम्य प्राणानायम्य ओं नमोऽस्मन्मन्दाय सहस्रमूर्तय सहस्रपादाक्ष शिरोरुबाहवे सहस्रनाम्ने पुरुषाय सहस्रकोटि युगधारिणे नमः युगधारिणे नमः नमोऽस्मन्मन्दाय सहस्रमूर्तये सहस्रपादाक्ष शिरोरुबाहवे सहस्रनाम्ने पुरुषाय सहस्रकोटि युगधारिणे नमः श्री प्रभ्राम्बादमेतरामलिङ्गेश्वरस्वामि दिव्यकल्याणमहोत्सवाङ्गत्वेन विवाहलीलाविनोदार्थं रक्षासूत्रसमर्पणं करिष्ये इत्युक्त्वा रक्षासूत्रमानीय क्षीरं सुदीयन्ति क्षीरेण प्रक्षाल्य तण्डुलपूर्णपात्रयो पर्यष्टपद्मगायामन्यस्य तस्मिन् शिवभेजें लगेत्वा गायन्ति तस्मिन् शिवभेजें लगेत्वा ॐ नमः शिवाय इति रक्षासूत्राय देवताभ्यो नमो नमः ध्याय येऽन्तरिक्षे देवतेभ्यो नमो नमः सर्पेभ्यो नमो नमः विश्वेत्तादे प्रवाच्याय जगद्भगवन्नन्द्रसंवदे पारावतं रत्वरजं व्रतं व स्वरभाय ऋषिबन्धवे तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इति रक्षासूत्रसमर्पणं सदाद्यान् नृपोऽन्यक्षन् गन्धर्वागश्च पितृलोकश्च विद्वान् भृगोन् नृपाङ्गिष्टाङ्गैरदोध सर्वान् कृतकां विश्वा यत्वा स्वायुष्यामादस्पदो विष्णोत्पन्न अन्तिमधर्म इच्च संहत्य प्रदेधारमदश्चतवश्चन्द्र हरते क्षिणो इति रक्षाबन्धनमुहूर्त शुभमुहूर्तोऽस्तु दिव्या श्री प्रभ्राम्बिकासमेत
రామలింగేశ్వరస్వామి దేవతా దివ్య కళ్యాణ మహోత్సవాంగత్వేన అస్మిన్ కృతపతిత బ్రాహ్మణానాం స్వాతస్మాత్ నిత్యకర్మానుష్ఠాన యోగ్యతావరధత్యర్థం సౌవర్ణయజ్ఞోపవేదధారణం గరిష్యే సౌవర్ణయజ్ఞోపవేదమానీయ క్షీరాని వృక్షాల్య తన్నలపూర్ణపాత్రయో ప్రియష్టపద్మకాయ ధర్మిరాయనమ పద్మకన్యకాయాం హిన్యస్య తస్మిన్ శివభయం లగేత్వా గాయత్రీం ధ్యాత్వా తప్తకాంజనవర్ణాభాం సమయస్థాపనేం వర చతుర్భుజ త్రినేత్రం చ గాయత్రీం నరోద్ర ఓం భూః యజ్ఞావేదం ప్రతిష్ఠాపయామి ఓం భువః యజ్ఞావేదం ప్రతిష్ఠాపయామి ఓం శుభః యజ్ఞావేదం ప్రతిష్ఠాపయామి ఓం భూర్భువః యజ్ఞావేదం ప్రతిష్ఠాపయామి యజ్ఞావేదదేవతాభ్యో నమో నమః ధ్యాయామి ధ్యానం ఆవాహనం మాదనం నవరత్నం మహాదనం పాద్యం మర్గ్యం రుద్దోదకస్నానం వస్త్రం దోపం దేవం నైవేద్యం నమస్కారం సమర్పయామి పవిత్రం ప్రజాపతేరస్తహజం పురస్తాద్ ఆయుక్షమక్రియం ప్రథమంజదుబ్రహ్మ యజ్ఞాపవేదం బలమస్తు తేజః తన్మహేశాయ విద్మహే వాగ్విసుప్తాయ దేవహే తన్న అక్షతులు తన్న శివ ప్రచోదయాద్ యజ్ఞాపవేదధారణ మహోత్తస్వ మహోత్తోస్తు తతః పార్వతే కన్యావరణార్థం సప్తమహర్షిగాన్ సంజ్ఞగాన్ శైవకర్మానుష్ఠాన నృతాన్ బ్రాహ్మణాయాయోః భస్మదక్షిలఫలదాంబూలాదకం దత్వా పరమేశ్వరస్య గౌరే ऋणेत्वमिदेषां विज्ञाप्य सौहृद समवेद मन्त्रावतो भरोन् बृहणीयादो परमेश्वरस्य गौरे वृणेत्वं गौर्यः परमेश्वरं वृणेत्व पशुक्मन्दे दत्ताभ्यां मन्त्राभ्यां मयुमन्त्रय पशुक्मन्दादेता सत्यदक्षिणपरे ब्रह्मरागम् अभिप्रदेदत अस्माकमिन्द्रव वयं निरोधे यष्टोम्यस्याञ्जातो भुवोदरे अनुरक्षरार्धवस्तन्त्वबन्धाय वेष्टकायो यन्दने वरेयं सवर्यव शम्भुकोरुणो सुष्यकं स्वयमस्तदेवाः हरिद्राकुङ्कुम फलताम्बूलादकं पुरस्कृत्य हिमवन्तं प्रवद निर्गुण निरञ्जन निर्विकल्प निरामय निराख्यात पञ्चारुजाय प्रवरान्वित परमजवदगोत्रोद्भवस्य परमजवधर्मनोधत्रे तीसिमल्लि पट्टुकोंडि निर्गुण निरञ्जन निर्विकल्प निरामय निराख्यात पञ्चारुजाय प्रवरान्वित परमजवदगोत्रोद्भवस्य सदाशिवशर्मणः पौत्राय निर्गुण निरञ्जन निर्विकल्प निरामय निराख्यात पञ्चारुजाय प्रवरान्वित परमजवदगोत्रोद्भवस्य महानडेश्वरशर्मणः पुत्राय चतुष्यागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निर्गुण निरञ्जन निर्विकल्प निरामय निराख्यात पञ्चारुजाय प्रवरान्वित परमजवदगोत्रोद्भवस्य श्रीरामलिङ्गेश्वरशर्मणे वराय काश्यपावस्तारणयत्रवत्रयारुजाय प्रवरान्वित काश्यपदगोत्रोद्भवस्य महामेरोन्नत्रे काश्यपावस्तारणयत्रवत्रयारुजाय प्रवरान्वित काश्यपदगोत्रोद्भवस्य मन्दराजरशर्मणः पौत्रे काश्यपावस्तारणयत्रवत्रयारुजाय प्रवरान्वित काश्यपदगोत्रोद्भवस्य हिमाचलशर्मणः पुत्रे काश्यपावस्तारणयत्रवत्रयारुजाय प्रवरान्वित काश्यपदगोत्रोद्भवीं श्री प्रवराम्बिका नाम्नीं कन्या ऋणेमहे ऋणेत्व दास्यामे तथा ब्रूयात् श्री प्रवराम्भातमेत रामलिङ्गेश्वरस्वामी दिव्यकल्याण महोत्सवाङ्गत्वेन श्रीमदः काश्यपदगोत्रोद्भवस्य हिमाचलशर्मणः पुत्र्यः श्री प्रवराम्बिका दिव्यकल्याण महोत्सवाङ्गत्वेन सकल विघ्नोपदान्त्यद्वारा रक्षासूत्रसमर्पणं करिष्ये इत्युक्त्वा रक्षासूत्रमानीय क्षीरेण वृक्षाल्य तण्डलपूर्णपात्रयो पर्यष्टपद्मकायामिन्यस्य तस्मिन् देवे वेजं लगयित्वा ॐ ह्रीं ह्रीं द्रीं ॐ ह्रीं ह्रीं द्रीं ॐ ह्रीं ह्रीं द्रीं श्रीमाता श्रीमहाराज्ञे श्रीमत्सिंहासनेश्वरे चिदग्निकुण्डसम्भूत देवकार्यसमुद्यत श्रीरक्षाबन्धनदेवताभ्यो नमो नमः ध्यानावाहनादि षोडशोपचारपूजां समर्पयामि नैवेद्यं प्रणबलाभ्य नवरंడి नैवेद्यं समर्पयामि ओम बृहस्थ अम्बवारिकी बृहस्तामक्षत्रप्रधरुत्तरष्टयो तुष्टभोजस्वपदमुग्रवेरं इंद्रस्तोमेन पञ्चदशेन मध्यमिदं वादेन सकलेन रक्ष ఇలా అలా అనుకోండి రక్ష కూర్చోండి కూర్చో గణ అలా పట్టుకోండి
ततो दिव्याभरणानि वासां जगोवो हिरण्याजगम्बलं कृत्वा यमं वस्त्राणि वे वसावसादेयोरच्युद्रामन्तवसर्ग श्री प्रभरांबाजमेध రామలింగేశ్వర స్వామి దివ్య కళ్యాణ మహోత్సవ కాలమందు స్వామివారికి తోటమూల వాస్తవ్యులు దొంతాల రామోజీరావు గారి దంపతులు స్వామివారికి నూతన పదవర్కద్వయం అమ్మవారికి నూతన పట్టుచీర సమర్పించరే ఇత్యాదికం నమస్కారం దేవేశోభుతవాహన పిత్రోపదైత్యేశ్వర కోడ వారే జపవనశ్చ కన్నరపదే రుద్రో దిక్పాలక శ్రీ గౌరీ జవయోర్వివాహతమయే కుర్వంతు వాం మంగళం శుభహోత్తష్టావధాన శుభలక్ష్మణష్టావధాన లక్ష్మీనారాయణ ఇలా పట్టుకుని ఉండాలి అయ్యే వరకు లక్ష్మీనారాయణష్టావధాన ఏళ్ళు చాపండి సావధాన శుభమహోత్తష్టావధాన శుభలక్ష్మణష్టావధాన లక్ష్మీనారాయణష్టావధాన लक्ष्मी सर्वजगत्त्रैकदा भूमस्वध भूमस्य भारते छाया सूर्यवध सुलोपधनय स्वाहा स्वारोन्दते देवे वारुणकन्यकाविरद अल्यायनोयायवदे श्रीगौरे जवयोर्विवाहसमये कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायणष्टावधान विश्वामित्रवदिष्टगोतव सुखव्याभयङ्करो भार्गवः भारद्वाजमलये कन्यवलव पारस्पोकुम्भोद्भौ मार्कण्डेय वन्दनाकृतमुख देवर्षयोगेश्वर श्री गौरी सवयोर्विवाहसमये कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायण सावधान काशेश्वरण शिरेश्वरो शुभमोज्जानेश्वर काञ्चीनाथदिगम्बरेश्वर हरो श्रीकाళहस्तेश्वर दाक्षारामपुरेशकुण्डलपदे श्रीव्यासकाशेश्वर श्री गौरी सवयोर्विवाहसमये कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायण सावधान श्रीरामेश्वर चुक्काराधवसरो कुंभ श्री कुंभकोणेश्वर केदारेश्वर महाबलेश्वर श्रीशैलमल्लेश्वर मायूरेश्वर वृद्धदेनया ब्रह्मेज मुक्तेश्वर श्री गौरीदेवयोर्विवाहसमये कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायण सावधान भूदेह परमेश्वर पुजपदे भूतप्रियं शङ्करः करुणेन्दे कलानिधे कलामूले दुर्गान्नदे वामाङ्गे हिमद्गरसदां गङ्गां कबद्धः प्रदः कल्याणोत्सवरदां कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायणष्टावधान ईशाद्धाङ्गनवादने भजवदेरानन्दसम्पद्दने कल्याणे गिरिनायकप्रियसदा गौरे भवाने जव श्रीपञ्चाक्षरमन्त्रपाठनरदा कात्यायने पार्वते कल्याणोत्सवरदां कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायणष्टावधान रत्नालङ्कृतः मरल्मतलसत्कल्याणसम्पद्दने शैलोचोद्यतराजराज पुरन्दरेन्द्रेश्वरो वीणावाद्यवचारसपदपदे कम्बेजकण्ठेश्वरः कल्याणोत्सव सरत्वरदां कुर्वन्तु वां मङ्गलं शुभहोत्तष्टावधान शुभलक्ष्मणष्टावधान लक्ष्मीनारायणष्टावधान सौभाग्यमेजं लगे सौभाग्यमेजं लगे ओम सौभाग्यमेजं लगे रतनरायम ओम ऐं कयेल ह्रीं क्लीं हसगलिक ह्रीं सौं सकल ह्रीं मांगल्यसूत्रदेवताभ्यो नमो नमः ध्यायामे ध्यानं वाहनं मातरं नवरत्नकं महादरं बाध्यं वर्गं शुद्धोदकस्नानं वस्त्रं दोपं देवं नैवेद्यं पकट्टुकोंडु नैवेद्यं समर्पयामि नमस्कारं समर्पयामि ओम ऐं ह्रीं ह्रीं कमले कमलालये प्रदेश प्रदेश ह्रीं ह्रीं ऐं महादेव्यै नमो नमः श्रीमाता श्रीमहाराज्ञे श्रीमत्सिंहासनेश्वरे चतुर्घ्नकुण्डसम्भूत देवकार्य समुज्झते
ఓం నమః శివాయ శంభో శంకర నమః శివాయ సాంబ సదాశివ సాంబ సదాశివ ఓం నమః మాంగళ్యం తంతునానేన లోకరక్షణ హేతునా కంఠే బధ్నానదవగేత్వం సంజీవ జలధస్సకం మాంగళ్యధారణ మహోత్సవ